ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे ऋग्यजुसामरूपाय वेदाहरणकर्मणे प्रणवोद्गीतवचसे महाश्वशिरसे नमः। श्रीमते वेदपुरुषाय नमः। श्रीलक्ष्मी हयग्रीव परब्रह्मणे नमः। श्रीमद्भागवते सप्तमं प्रथमस्कन्धे अथ सप्तदश सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनथवद्दण्डस्तं च वृषलं तद्वृषनिपलाञ्छनं वृषं मृणालधबलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं सुद्रताडितम् गां च धर्मदुदां दीनां वृषं शूद्रपदाहृतं बिभत्सां शास्त्रुपदनां क्षमां यवसमिच्छतीं पप्रच्छरथमारूढ कार्तस्वपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाद्दंस्य बलान् बलि नरदेवो शिवेशेण नतवत् कर्मणा द्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीवधन्वना स्वच्योष्यान् रहसि प्रहरन् पदमर्हसि त्वं वा मृणालधबलपादैर्न्यूनः पदाचरण वृषरूपेण किं कश्चिद्देवो न परिखेदयन् न जातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले नुपतन्त्यस्मिन् विना ते प्राणिनं शुचः मा सौरभियानुशुचोऽभ्येतु ते वृषलाद्भयं मा रोदिरम्बभद्रं ते खलानां मयि शास्तरी यस्य राष्ट्रे प्रजां सर्वास्त्रास्यन्ते साध्वसाधुवि तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भतो भगो गतिः एष राज्ञं परो धर्मो ह्यार्तानामार्तिनिग्रह अत एनं वदिष्यामि भूतद्रोहमसत्तमम् को वृषत्तव पादां स्त्रीं सौरभेय चतुष्पदमा भुवं स्वादृशा राष्ट्रे राज्ञं कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं साधु नाम कृतागसम् आत्मवैरूप्यकरतारं प्रार्थनं कीर्तिदूषणं जनेनागस्यदं युञ्जन् सर्वतोष्य च मद्भयं साधूनां भद्रमेव स्यादसाधु दमने कृते अनागस्त्विह भूतेषु य आगस्कृन्निरङ्कुशम् आहर्तास्मि भुजं साक्षादमर्त्यस्यापि साङ्गदम् राज्ञो हि परमो धर्म स्वधर्मस्थानुपालनं शासतोऽन्यान् यथा शास्त्रमनापद्युत्पथानिह धर्म उवाच एतद्व पाण्डवेयानां युक्तमार्ताभयं वच येषां गुणगणे कृष्णौ द्वौत्याद्यौ भगवान् कृतः न वयं क्लेशबीजानि यतस्यु पुरुषर्षभ पुरुषं तं बीजानीमु वाक्यभेदविमोहिताः केचिद्विकल्पवसना आहुरात्मानमात्मनः दैवमन्यपरे मन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यादिथिकेष्वपि निश्चयम् तत्रानुरूपं राजर्षे बिम्बृशश्रमनिशयाम् सुत उवाच एवं धर्मे प्रवदति स सम्राट् द्विजसत्तमम् समाहितेन मनसा विखेदः पर्यचष्टताम् राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथ वा देवमायया नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानामिति निश्चय तपः शौचं दया सत्यमिति पादाः कृते कृताः अधर्मां शैस्त्रयो भग्नाः स्मयसङ्गमदैस्तवम् इदानीं धर्मं पादस्ति सत्यं निर्वर्तयेद्यत तं जिगृह्यते धर्मो यमन्द्रेते नैधितः कलिः इयं च भूर्भगवता न्यसितोरुबरा सती श्रीमद्भिस्तत्पदन्यासैः सर्वतः कृतकौतुकाम् सुचत्यश्रुकला साध्वी दुर्भगे बुज्जिताधुना अब्रह्मण्य नृपव्याजा शूद्रा वक्ष्यन्ति मामिति इति धर्मं महिं चैव सान्त्वयित्वा महारथ निशातामाददे खड्गं कलयि धर्महेतवे
तं जिघां समुभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयव्यूहलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावदित् श्लोक्य आह चेदं हसन्निभम् राजोवाच न ते गुडाकेशयशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीयेत्वमधर्मबन्धुः त्वं वर्तमानं नरदेवदेः स्वनुप्रवृत्त्योऽयमधर्मपूगः लोभो नृतं चौर्यमनार्यमोहो ज्येष्ठा क्षमाया कलहस्तम्भम् न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मा वर्ते यत्र यजन्ति यज्ञैर्यज्ञेश्वरं यज्ञविता न विज्ञाः यस्मिन् हरिर्भगवान् यज्यमान ईज्यामूर्तिर्यजतां संतनोति कामान् मोगान् स्थिरजङ्गमानामन्तर्बहिर्वायुरिशैयुरिवै स आत्मा सुतौ वाच परीक्षितैवमादिष्ट सकलिर्जातवेपथुः तमुद्यतां सीमाहेतं दण्डपाणिमिवोद्यतं कलिरुवाच यत्र क्वचन वक्ष्यामि सार्वभौमतभाग्ययं लक्ष्ये तत्र तत्रापि त्वामात्तेषु सरासनं तन्मे धर्मभृतां श्रेष्ठस्थानं निर्दिष्टुमर्हसि यत्रैव नियतो वत्सात्तिष्ठं तेनुशासनं सुतौ वाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियासुना यत्रा धर्म चतुर्विधा पुनश्च याचमानाय जातरूपमदात् प्रभु ततो नृतं मदं कामं रजो वैरं च पंचमम् अमुनि पंचस्थानानि यधर्म प्रवकलि औत्तरोयेण दत्तानि न्यवसत्तनिदेशकृत् अथैतानि न सेवित बुभुषु पुरुष क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तपः शौचं दयामिति प्रतिसन्दद आश्वास्य महिं च समवर्धयत् स एष एतह्यर्ध्यस्त आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विवीक्ष्यता आस्तेऽधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजाह्वये महाभागश्चक्रवर्ती बृहच्छ्रवा इत्थं भूतानुभावोऽयमभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽमरै नमः। अथाष्टादश श्रुतौ वाच यो वै द्रोण्यस्त्रविप्लुष्टो न मातुरुदरे मृतम् अनुग्रहात् भगवतः कृष्णस्य अद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुपयाद् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं जिज्ञाता जितसंस्थितः वैयासकेर्जहौ शिष्यो गङ्गायं स्वं कलेवरं नोत्तमश्लोकवार्तानां जुखतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपि यः सर्वतः यावद्दिशो महानुर्व्यमाभिमन्यवै करात् यस्मिन्नः निजर्येव भगवानुत्ससर्जगाम् तदेविहानुवृत्तो सावधर्म प्रवकलिः नानुद्वेष्टि कलिं सम्राट् सारङ्गैव सारभुक् कुशलान्यासु सिद्ध्यन्ति नो नेतराणि कृतानि यत् किं नु बालेषु सूरेण कलिना धीरभीरुणा अप्रमत्तः प्रवृत्तेषु यो वृकोनुसुन्दृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतमाख्यानं यद् पृच्छतं या कथा भगवतं कथनीयोरुकर्मण गुणकर्माश्रयाः पुंवि संसेव्यास्तबुभुषुभिः ऋषयौचुः सुतजीवसमा सौम्य प्राशाश्वतिर्विशदं यशं यस्त्वं शीशं संशसि कृष्णस्य मर्त्यानाममृतं हिनः कर्मण्यस्मिन्नाश्वसे धूमधूम्रात्मनां भवान् आपायाति गोविन्दपादपद्मासवं मधु तुलयामलभेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गीं सङ्गस्य मर्त्यानां किमुताशिष को नाम तृप्येद् रसविद् कथायां महत्तमेकान्तपरायणस्य
नान्तं गुणानाम गुणस्य जग्मुर्योगीश्वराय भवपाद्ममुख्याम् तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतं नोऽपि तनोति विद्वत् स वै महाभागवतः परीक्षितेन पवर्गाख्यमदभ्रबुद्धि ज्ञानेन वैयासखि शब्दितेन भेजे खगेन्द्रध्वजपादमूलं तन्न परं पुण्यमसंवृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवतभिरामं श्रुत उवाच अहो वयं जन्मभृतोऽद्य स्म वृद्धानुवृत्त्यापि विलोमजाता दौष्कुल्यमादिं विदुनोति शीघ्रं महत्तमानमभिधानयोग कुतः पुनर्गृह्णतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद्यमनन्तमाहो एतावतालं ननुसूचितेन गुणैरसाम्यानतिशायनस्य हित्वेतरान् प्रार्थयतु विभूतिर्यस्याङ्घ्रिरेणुं जुषतेन वीप्सो अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्बं शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थं यत्रानुरक्ता स शैवधीराव्यपोय्यदेहादिषु सङ्गमूढम् व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन् हिंसोपशम स्वधर्म अयं विपृष्टोर्यमणो भवद्वीराचक्ष आत्मभगमोऽत्र यावत् नभः पतन्त्यात्मसमं पतत्रिणास्तथा समं विष्णुगतिं विपस्थितः एकदा धनुरुद्यम्य विचरन् मृगयं वने मृगाननुगतः श्रान्तच्छुदितस्त्रिशतं त्रिशितो वृषम् जलाशयमचक्षाणा प्राविवेश तमाश्रमं ददर्श मुनिमासेनं शान्तं मिलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनुबुद्धिमुपारतं स्थानत्रयात्परं प्राप्तं ब्रह्मभूतमविक्रियम् विप्रकीर्णजटाच्छन्नं रौरवीणाजिनेन च विशिष्य तालुरुदकं तथा भूतमया च तम् अलब्धतृणभूम्यादिरसम्प्राप्तार्घ्यसून्द्रितः अवज्ञातमिवात्मानं मन्यमानसुकोपहम् अभूतपूर्वः सहसाच्छुत्रिभ्यः मर्दितात्मनः ब्राह्मण्यं प्रत्यभूद्ब्रह्मन्मत्सरो मन्युरेव च स तु ब्रह्मऋषेरंसि गतां सुमुरगं दृशा विनिर्गच्छन् धनुष्कोट्यनिधाय परमागमत् एष किं निद्वृताशेषकरणो मिलिते क्षणः मृषा समाधिराहोस्वित् किं नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीप्नं बालिभुजामिव स्वामिन्यकं यत्तासानं द्वारपानं सुनामिव ब्राह्मणे छत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्तसभाण्डं भोक्तुमर्हति कृष्णे गते भगवते शास्तं युर्पथगामिनां तद्भिन्नसेतनुद्याहं सास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षो वयस्यान्द्रिषि बालकः क्लौशिक्यां पौपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षक सप्तमे हनि दङ्क्षति स्म कुलाङ्गारं चोदितो न मे ततद्रुहम् ततोऽभ्येत्याश्रमं बालो गले सर्पकले वरं पितरं वीक्षदुःखार्तो मुक्तकण्ठोरुरोधः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वं स्मृतोरगं विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्दिरोदिषि केन वा ते अपकृतमित्युक्तः स न्यवेदयत् निशम्य सप्तमतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत् अहो बतां हो महदज्ञते कृतमल्पीयसि द्रोह उरुरुदमोद्धृताः नभेन्द्रिभिर्नरदेवं तराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विसहेडगुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाणो नरदेव नाम्नि रथाङ्गपाणभयमङ्गलौकः
तदा हि चौरो प्रचुरो विनङ्क्ष्यत्यरक्ष्यमाणो बिभरूथवत् क्षणात् तद्यदद्यनहं पापमुपैतनन्वयं यन्नष्टनाथस्य वसुर्विलुम्बकात् परस्परं नन्ति सपन्ते वृञ्जते पशून् स्त्रियोर्थान् पुरुषस्य भोजनाः तदार्यधर्मस्य विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमय ततोर्धकामाभिनिवेशितात्मनां सूनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः सतु सम्राट् बृहत्सभाः साक्षन्महाभागवतो राजर्षिर्हयमेधयात् क्षुत्रिश्रमयुतो दीनो नैवास्मत्सापमर्हति अपापेषु स्वभृत्तेमर्हति अपापेषु स्वभृत्तेषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः सप्ताः क्षिप्ताहता अपि नास्य तत्प्रत्वीकुर्वन्ति तद्भक्ताः प्रभवोऽपिः इति पुत्रकृताधेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परे द्वन्द्वेषु योजिताः न व्यथन्ति न ऋष्यन्ति यत आत्मा गुणाश्रयाः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापो प्रलम्बनं नाम अष्टादशों हरये नमः। श्री कृष्ण गोविंद हरे मुरारे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्णं गोविंद दामोदर माधवेति हरे नमः। एकोनविंशं सुतौवाच महीपतिस्त्वथ तत्कर्म गर्यं किञ्चिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वगनिष्कृताय मे यक्षा न कुर्यं पुनरेव मद्दा अद्यैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत्पापी यसिं धीर्द्विजदेव गोभ्य सचिन्तयन्नित्थमथा शृणोद्यथा मुने सुतोक्तो निरीतिस्तच्छक्काख्यं मुनेः सुतोक्तो निरीतिस्तच्छक्काख्यहं ससाधु मेनेन चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम् अथो विहाये मम सुञ्चलोकं विमर्शितो हेयतया पुरस्तात् कृष्णं गृसेवा मदिमन्यमाना उपाविशत् प्रायममर्त्यनद्यं या वैलसच्छ्री तुलसी बिम्बेश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्रे पुनातिलोकानुभयत्र शेषान् कसां न सेवेतमरिष्यमाण इति व्यवच्छिद्द स पाण्डवेयं प्रायो प्रविशं प्रति विष्णुवाद्यं दद्यो मुकुन्दं ग्रीमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्ग तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्र वसिष्ठस्य वनाशरद्वा नरिष्ठनोमिर्भृगुराङ्गिराश्च पराशरो गादिसुतोऽथ राम उत्तथ्य इन्द्र प्रमदेदमबाहौ मेधातिथिर्देवल आष्टिसेडो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिर्द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षि वर्या राजर्षि वर्या अरुणादयश्च नानार्षे अप्रवरान् समेतान् अभ्यर्च राजा शिरसा भवन्दे सुखोपविष्टे स्वततेषु भूयः कृत प्रणाम स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितो गृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणं महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचात् दूरात् विसृष्टं बत गर्ह्यकारमः तस्यैव मेधस्य परावरेषु व्यसक्तचित्तस्य गृहे स्ववीक्षणं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमासुरत्ते
तमोपयातं प्रतियन्तु विप्रा गंगां च देवी धृतिचेतमेषे द्विजोपसृष्ट कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथः पुनश्च भूयद् भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सूयम्यामुपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजध्ववसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूलास्ते समुद्रपत्ने ससुतन्यस्तवारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे द्विदेव सङ्गाः प्रशम्य भूमौभ्यं किरन् प्रसूनेर्मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वैश्वमुपागतां ये प्रशस्य साद्वैत्यनुमोदमानाः ऊचु प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु सोऽध्यासनं राजकिरीटजुष्टं सद्युजहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कलेबरं यावदसो विहाय लोकं परं वीरजस्कं विशोकं यास्यत्ययं भागवत प्रदान आश्रुत्य तदृषिगणः वचः परीक्षित समं मधुच्युद्गुरुवचाभ्यलीकम् आवासते नानभिनन्द्य युक्ताय शुश्रूषमाणचरितानि विष्णोः समागताः सर्वत्र एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नियाथवा मूत्रं च कश्चनार्थं वृत्ति परानुग्रहमात्मशीलं ततश्च वः पृच्छ्यामिमं विपृच्छे विश्रम्य विप्रायिति कृत्यतायां सर्वात्मनां म्रियमाणैश्च कृत्यं शुद्धं च तत्रावृषताभियुक्ताः तत्राभवद् भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्ष्य अलक्ष्यलिङ्गो निजलावतुष्टो वृतश्च बालैरवधूतवेषः तं द्वष्टवर्षं सुकुमारपादकरोरुबाह्वं सकपोलगात्रम् चार्वायताञ्छुन्न सतुल्यकर्णा शुभ्राननं कम्बुसुजातकण्ठं निगूढजत्रुं पृथुतुङ्गवक्षसमावर्तनाभिं बलिबल्गुदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं समरोत्तमाभं श्यामं सदापीच्य वयुङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युस्थितास्ते मुनयः श्वासनेभ्यस्तलक्षणज्ञा अपि गूढवर्चसं स विष्णुरातोतिथय आगतायं तस्मै सपर्यं शिरसा जार ततो निवृत्ता ह्यबुधा स्त्रियोर्वकं महासुने महंहनेशोपविवेश पूजितः स संवृतस्तत्र महान्महीयसं ब्रह्मर्षि देवर्षि संगैः व्यरुचतालं भगवान् यथेन्दुग्रहर्षतारानिकरे परितः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितः कृताञ्जलिर्नत्वा गिरासून्द्रितयान्वपृच्छतं परीक्षित उवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः छत्रबन्धव कृपया तिथिरूपेण भवद्भिस्तीर्थका कृताः येषां संस्मरणात् पुंसां सद्य शुद्ध्यन्ति वै गृहा किं पुनर्दर्शन स्पर्श पादशौचासनादिभिः सान्निध्यते महायोगिन् पातकानि महन्त्यभि सद्यो नश्यन्ति वै पुंसां विष्णुरीं वसुरेतराः अपि मे भगवान् प्रीतः कृष्णपाण्डुसुतः प्रिय पैतृस्वस्य प्रीत्यर्थं तद्गोत्रस्य बान्धव अन्यथा ते व्यक्तगतिर्दर्शनं न कथं नृणां नितरां म्रियमाणानां संसिद्धशबनीयस अत पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्चोतव्यमथो जाप्यं यत्कर्तव्यं नृभिः प्रभोः स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययं नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनाम् न लक्ष्यते अवस्थानमपि गोदोहनं क्वचित् सुत उवाच एवमाभासितः पृष्टः स राज्ञस्लक्षणया गिरा प्रत्यभासत धर्मज्ञो भगवान् बादरायणिः एवमाभासितः पृष्टः स राज्ञस्लक्षणया गिरा प्रत्यभासत धर्मज्ञो भगवान् बादरायणिः ओम जय जय श्रीमद् भागवते महापुराणे वैयासिक्यामष्टादशसहस्रं पारमहंस्यां संहितायां प्रथमस्कन्धे सुखागमनं नाम एकोनविंशोऽध्यायः हरे नमः। श्री कृष्ण गोविंद हरे मुरारे
हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्णं गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति। श्री कृष्ण चंद्र